తులసి కాస్త వేసుకోండి. గరికి ఉంది కదా, గరికి కాస్త వేసుకోండి. తులసి వేసుకోండి. బిల్పత్రులు ఉందా? బిల్పత్రులు వేసుకోండి. నీళ్ళు వేసుకోండి. ఓం దక్షయోరావృణీమహే గాతుం విఘ్నాయ గాతుం విఘ్నపతగే दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेशजं शन्नो अस्तु द्विपदेः सञ्जतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वतो कृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुषगे वेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणः यदन्नेनाधिरोहति एतावानस्य महिमश्च पूरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्भवदैः पुरुषः पादोस्यः भवात् पुनः ततो विश्वं व्यक्रामत शासनानशने अभि तस्मात् विराडजागत विराजोऽधिपूरुषः स जातो अत्यरिच्छत पश्चात् भूमिमतो पुनः यत्पुरुषेण हविषाः देवा यज्ञमतन्वद वसन्तोऽस्यासीदाज्यं ग्रीष्महिद्मः शरद्भविः सप्तास्यासन्वरिदयः त्रिसप्तसमिदकृताः देवा यद्यज्ञं तस्सामानि जिग्धिरे सन्धागुंस जिग्धिरे तस्मात् यजुस्तस्मादजागत तस्माज्जाता अजावयः यत्पुरुषं वदतुः कथिताव्यकल्पयन् बाहो का भूरूपणोऽस्य मुखमासीत् बाहूतदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजागत चन्द्रमा मनसोज्जातः चक्षु नामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्भान् प्रदितस्रदस्रः त्वमेव विद्वान् अमृतः भवति नान्यः पन्था विद्यते गणाय प्रजापतिश्चरति गर्भे अन्तः अजागमानो बहुधा विजागते तस्य धीरा वरिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आदवति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्मैवं ब्राह्मणो विद्यात् तस्य देवा अशन्वशेः प्रेष्ठदे लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपो अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छय्योरावृणीमहे गातुं विघ्नाय गातुं विघ्नपदये दैवीः स्वस्तिरस्तु नः अमृताभिषेको अस्तु ॐ लक्ष्मीं क्षीरसमुद्रातनयां श्रीरङ्गरामेश्वरीं दासीभूतसमस्तदेवनिधां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धगुरुं ब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सर्वनिदः दिवेदः सनःपरुषदुर्गाणि पुष्पानावेव सुन्दुरिधातिगृहे तामग्निवर्णां नमसात्वनन्दीं वैरोचनीं कर्मबले चतुष्टाहं दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारगानव्यो अस्मान् स्वस्ति वरद दुर्गाणि विश्वाः पूष्टपृथ्वी बहुलान पुण्ये भव तोकागतनगागश्रियोः विश्वानि नो दुर्गः जातवेदसिन्धुन्नाव दुरितादिपर्षे अग्ने अत्रिवन्मनसा पुनः नोऽस्माकं बोध्यविदा तनूनां कृतनाचितकं सहमानमुग्रमग्निकम् उभयम परमात् सदस्तात् सनःपरुषदुर्गाणि विश्वाक्षामद्देवो अतिदुरितातिग्निः प्रत्योषिकवीर्योद्वरेशनाच्च होतानव्यत् सत्सि स्वाञ्छाः अग्ने तनुमं विप्रयस्व स्वभ्यं मूर्धं నీళ్ళు వేసేయండి ఆపోహిష్టాం యో హస్తాన్ ఊర్ధ్వ ధాతనామ హేరణాయ చక్షుషే यो वश्यपतमो रसः तस्य भाजयते हनः उषधीरिव मातरः तस्मारङ्गभावो यस्य क्षयाय जन्मदापो जनयदा जनः शुद्धोदकस्नानं समर्पयामि